Ram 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 Sarvebhyah Suprabhatam. Welcome to the ninth class of Learn to Chant the Yoga Sutras of Patanjali. Gurureva gatir gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroh मतिरस्ति गुरौ मम पाहि गुरो। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि. So far, we've learned the first two padas, Samadhi Padaha and Sadhana Padaha. Today, we'll start learning the third pada, which is called Vibhuti Padaha. So this has 56 sutras. Let us start learning. अथ पातञ्जलयोगसूत्राणि अथ तृतीयो विभूतिपादः। अथ पातञ्जलयोगसूत्राणि अथ तृतीयो विभूतिपादः। अथ पातञ्जलयोगसूत्राणि अथ तृतीयो विभूतिपादः। The first sutra here is Desha Bandhah Chittasya Dharana. So in yesterday's class, we saw the definitions of asana, pranayama until there. So in the Ashtanga Yogas, from yama, niyama, asana, pratyahara, pranayama, dharana, dhyana, samadhi. So the next three things we'll be seeing here. So when told together, it becomes Deshabandhaschittasya Dharana. Deshabandhah. देशबन्धः देशबन्धः। चित्तस्य धारणा। चित्तस्य धारणा चित्तस्य धारणा। देशबन्धश्चित्तस्य धारणा। देशबन्धश्चित्तस्य धारणा देशबन्धश्चित्तस्य धारणा। Next one, tatra pratyaya ekatanata, which becomes pratyayakatanata dhyanam. Pratyayakatanata dhyanam. Tatra pratyayakatanata. तत्र प्रत्ययैकतानता तत्र प्रत्ययैकतानता। ध्यानम्। ध्यानम् ध्यानम्। तत्र प्रत्ययैकतानता ध्यानम्। तत्र प्रत्ययैकतानता ध्यानम् तत्र प्रत्ययैकतानता ध्यानम्। Uttamam. So we saw dharana dhyanam. Here we get samadhihi. The third sutra is tat eva tadeva artha matra nirbhasam. Tadevartha matra nirbhasam svarupa shunyam iva samadhihi. Svarupa shunyam iva samadhihi. त्रय् अनुवदतु। तदेवार्थमात्र निर्भासम्। तदेवार्थमात्र निर्भासम्। तदेवार्थमात्रनिर्भासम् स्वरूपशून्यमिव समाधिः। स्वरूपशून्यमिव समाधिः। स्वरूपशून्यमिव समाधिः। तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः। तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः। तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः। उत्तमम्। Fourth sutra, त्रयम् एकत्र संयमः। So it becomes त्रयमेकत्र संयमः। त्रयमेकत्र। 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 संयमः। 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 त्रयमेकत्र संयमः। त्रयमेकत्र संयमः। त्रयमेकत्र संयमः। उत्तमम्। Fifth one, तत् जयात् becomes तज्जयात् प्रज्ञा आलोकः। That will be प्रज्ञालोकः। तज्जयात् प्रज्ञालोकः। तज्जयात्। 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 प्रज्ञालोकः। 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 तज्जयात् प्रज्ञालोकः। तज्जयात् प्रज्ञालोकः। तज्जयात् प्रज्ञालोकः। उत्तमम्। Sixth sutra, तस्य भूमिषु, roll the tongue for sh, भूमिषु विनियोगः। तस्य भूमिषु। तस्य भूमिषु। तस्य भूमिषु। विनियोगः। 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 तस्य भूमिषु विनियोगः। तस्य भूमिषु विनियोगः। तस्य भूमिषु विनियोगः। Seventh sutra, त्रयम् अन्तरङ्गं पूर्वेभ्यः। त्रयमन्तरङ्गं पूर्वेभ्यः। Let's learn this. त्रयमन्तरङ्गम्। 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 पूर्वेभ्यः। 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 त्रयमन्तरङ्गं पूर्वेभ्यः। त्रयमन्तरङ्गं पूर्वेभ्यः। त्रयमन्तरङ्गं पूर्वेभ्यः। उत्तमम्। The eighth sutra is तत् अपि becomes तदपि बहिरङ्गं निर्बीजस्य। That becomes बहिरङ्गं निर्बीजस्य। तदपि बहिरङ्गम्। तदपि बहिरङ्गम्। तदपि बहिरङ्गम्। निर्बीजस्य। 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 तदपि बहिरङ्गं निर्बीजस्य। तदपि बहिरङ्गं निर्बीजस्य। तदपि बहिरङ्गं निर्बीजस्य। Ninth sutra, The words here are Vyutthana, Nirodha, Samskarayoho, Vyutthana, Nirodha, Samskarayoho, Abhibhava, Pradurbhavau, Samskarayorabhibhava. There's a R that comes in. Abhibhava Pradurbhavau, Nirodha, Kshana, Chitta Anvayah becomes Chittanvayah, Nirodha Kshana Chittanvayah, Nirodha Parinamah, Chittanvayo Nirodha Parinamah. Just looks a little longer, but we've come across most of the words already, so it'll be easier to learn. Vyutthana, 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 Nirodha Samskarayoho, Nirodha Samskarayoho, Nirodha Samskarayoho, Abhibhava, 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 Pradurbhavau, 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 Nirodha, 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 Kshanachittanvayah, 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 Nirodha Parinamah, Nirodha Parinamah, Nirodha Parinamah, Vyutthana Nirodha Samskarayoho, Vyutthana Nirodha Samskarayoho, Vyutthana Nirodha Samskarayoho, Abhibhava Pradurbhavau, Abhibhava Pradurbhavau, Abhibhava Pradurbhavau, Nirodha Kshanachittanvayo Nirodha Parinamah, Nirodha Kshanachittanvayo Nirodha Parinamah, Nirodha Kshanachittanvayo Nirodha Parinamah, Vyutthana Nirodha Samskarayorabhibhava Pradurbhavau, Vyutthana Nirodha Samskarayorabhibhava Pradurbhavau, Vyutthana Nirodha Samskarayor Abhibhava Pradurbhavau, Nirodha Kshanachittanvayo Nirodha Parinamah, Nirodha Kshanachittanvayo Nirodha Parinamah, Nirodha Kshanachittanvayo Nirodha Parinamah. Uttamam, let's try the full sutra now. Vyutthana Nirodha Samskarayorabhibhava Pradurbhavau Nirodha Kshanachittanvayo Nirodha Parinamah, Vyutthana Nirodha Samskarayorabhibhava Pradurbhavau Nirodha Kshanachittanvayo Nirodha Parinamah, Vyutthana Nirodha Samskarayorabhibhava Pradurbhavau Nirodha Kshanachittanvayo चित्तान्वयो निरोध परिणामः। Uttamam. Let's go to the 10th sutra. Tasya prashantavahita samskarat. Tasya prashantavahita samskarat. Tasya prashantavahita. तस्य प्रशान्तवाहिता। तस्य प्रशान्तवाहिता। Samskarat. संस्कारात्। संस्कारात्। तस्य प्रशान्तवाहिता संस्कारात्। तस्य प्रशान्तवाहिता संस्कारात्। तस्य प्रशान्तवाहिता संस्कारात्। Tamam. 11th sutra. Sarvarthata ekagratayoho. That becomes sarvarthataikagratayoho. Kshaya udayau. That will be kshayodayau. Chittasya samadhi parinamah. When telling it together, there has to be the two dots, the visarga completely told, since it is occurring before the letter ksha. So that will be sarvarthataikagratayoho kshayodayau chittasya samadhi parinamah. Let's learn this now. Sarvarthataikagratayoho. सर्वार्थतैकाग्रतयोः। सर्वार्थतैकाग्रतयोः। Kshayodayau. क्षयोदयौ। क्षयोदयौ। Chittasya. चित्तस्य। चित्तस्य। Samadhi parinamah. समाधिपरिणामः। समाधिपरिणामः। Sarvarthataikagratayoho. सर्वार्थतैकाग्रतयोः। सर्वार्थतैकाग्रतयोः। Kshayodayau chittasya samadhi parinamah. क्षयोदयौ चित्तस्य समाधिपरिणामः। क्षयोदयौ चित्तस्य समाधिपरिणामः। Full sutra now. Sarvarthataikagratayoho kshayodayau chittasya samadhi parinamah. सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः। सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः। Uttamam. 12th sutra. Tatah punah. That becomes tatah punah. Shanta uditau. Shantoditau. Punah shantoditau. Tulya pratyayau. There's a stress in each place. Tulya pratyayau. Chittasya ekagrata parinamah. Chittasyaikagrata parinamah. Tatah punah. ततः पुनः। ततः पुनः। Shantoditau. शान्तोदितौ। शान्तोदितौ। Tulya pratyayau. तुल्यप्रत्ययौ। तुल्यप्रत्ययौ। Chittasyaikagrata तस्यैकाग्रता परिणामः। चित्तस्यैकाग्रता परिणामः। चित्तस्यैकाग्रता परिणामः। ततः पुनः शान्तोदितौ। ततः पुनः शान्तोदितौ। ततः पुनः शान्तोदितौ। तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः। तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः। तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः। Let's try the full sutra now. ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः। ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः। ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः। उत्तमम्। Next one, 13th sutra. एतेन भूत इन्द्रियेषु भूतेन्द्रियेषु धर्म लक्षण अवस्था परिणामाः धर्मलक्षणावस्थापरिणामाः व्याख्याताः परिणामा व्याख्याताः। एतेन भूतेन्द्रियेषु। एतेन भूतेन्द्रियेषु। एतेन भूतेन्द्रियेषु। धर्मलक्षणावस्थापरिणामाः। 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 व्याख्याताः। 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 एतेन भूतेन्द्रियेषु। एतेन भूतेन्द्रियेषु। एतेन भूतेन्द्रियेषु। धर्मलक्षणावस्थापरिणामा व्याख्याताः। धर्मलक्षणावस्थापरिणामा व्याख्याताः। धर्मलक्षणावस्थापरिणामा व्याख्याताः। Full sutra now. एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः। एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः। एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः। उत्तमम्। 14th sutra. शान्त उदित शान्तोदित अव्यपदेश्य। उदित अव्यपदेश्य becomes उदिताव्यपदेश्य। धर्म अनुपाती धर्मी धर्मानुपाती धर्मी। शान्तोदिताव्यपदेश्य धर्मानुपाती धर्मी। शान्तोदित। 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 अव्यपदेश्य। अव्यपदेश्य। अव्यपदेश्य धर्मानुपाती धर्मी धर्मानुपाती धर्मी धर्मानुपाती धर्मी शान्तोदिता व्यपदेश्य शान्तोदिता व्यपदेश्य शान्तोदिता व्यपदेश्य धर्मानुपाती धर्मी धर्मानुपाती धर्मी धर्मानुपाती धर्मी शान्तोदिता व्यपदेश्य धर्मानुपाती धर्मी शान्तोदिता व्यपदेश्य धर्मानुपाती धर्मी शान्तोदिता व्यपदेश्य धर्मानुपाती धर्मी। Uttamam. Let us learn one more sutra for today. 15th sutra. Krama anyatvam anyatvam kramanyatvam parinama anyatve, that is parinamanyatve hetuhu. Kramanyatvam parinamanyatve hetuhu. Kramanyatvam क्रमान्यत्वं क्रमान्यत्वं परिणामान्यत्वे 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 हेतुः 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 क्रमान्यत्वं परिणामान्यत्वे हेतुः क्रमान्यत्वं परिणामान्यत्वे हेतुः क्रमान्यत्वं परिणामान्यत्वे हेतुः। उत्तमम्। धन्यवादाः त्रयी। Let us all chant these first 15 sutras together, and after this we'll take up if there are questions, if any, and practice the yesterday's sutras for 5 minutes. अथ पातञ्जलयोगसूत्राणि अथ तृतीयो विभूतिपादः देशबन्धश्चित्तस्य धारणा तत्र प्रत्ययैकतानता ध्यानम् तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयमन्तरङ्गं पूर्वेभ्यः तदपि बहिरङ्गं निर्बीजस्य व्युत्थाननिरोधसंस्कारयोरभिभवप्रादुर्भावौ निरोधक्षणचित्तान्वयो निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्था परिणामा व्याख्याताः। शान्तोदिता व्यपदेश्य धर्मानुपाती धर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः. So this way, by chanting the sutras, there are innumerable benefits. So your entire day will go well. If there are any sleep issues, just by the chanting of the sutras, it is said that it has been sorted. So like this, let us continue practicing. Those of you willing to chant, please raise your hands. R. Krishnan Mahodaya. Ram Ram. Ram Ram Mahodaya. नमस्कार। Namaste. सत्वशुद्धि सौमनस ऐकारग्रेय इंद्रिय यजात्म दर्शना योग यत्वानि च। Okay. Manasyekagriyendriya Mahodaya, one more. Okay. Santosh आदनु धनु आत्म सुख लाभः। Ha. Santoshat anuttama sukhalabhah. Santosh धन्यवादाः। हा. संतोष संतोष सन्तोषात् अनुत्तम सुखलाभः। संतोषात् अनुत्तम सुख लाभः। Yes. उत्तमं महोदय, धन्यवादाः। धन्यवादः। चम्पकलक्ष्मी भगिनी। नमो नमः। नमस्ते। कायेन्द्रियसिद्धिरशुद्धिक्षया तपसः। Very good. स्वाध्यायादिष्टदेवता सम्प्रयोगः। उत्तमं भगिनी, धन्यवादाः। धन्यवादः। रवि महोदय। Ram Ram Ram. Ram Ram Ram. समाधिः सिद्धिरीश्वर प्रणिधानात्। Okay, told very well, but after samadhi there is no stress since it is just siddhi. Samadhi siddhi. समाधि सिद्धिरीश्वर प्रणिधानात्। Excellent. One more Mahodaya. स्थिरसुखमासनम्। Excellent. धन्यवादाः रवि महोदय। धन्यवादः। मधुबाला भगिनी। प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम्। उत्तमं। One more sutra. ततो द्वन्द्वानभिघातः। Okay. ततो द्वन्द्वानभिघातः। ततो द्वन्द्वानभिघातः। उत्तमं भगिनी, धन्यवादाः। धन्यवादः। पद्मा भगिनी। राम राम मैम। राम राम। तस्मिन् सति श्वास प्रश्वासयोर्गतिविच्छेदः प्राणायामः। Excellent भगिनी, उत्तमं। This one as well. बाह्याभ्यन्तरस्तम्भवृत्ते देशकालसङ्ख्यादि सङ्ख्यादिभिः परिदृष्टो दीर्घसूक्ष्मः। Okay, very well told, Bhagini. Just two places. Sankhyabhihi. It is Sankhyabhihi, no Adi. Vrittir Desha. While telling, it might sound as Vrittir Desha. So, do you want to try one more time, Bhagini? बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः। Excellent. Uttamam, Bhagini. Dhanyavadaha. Vidyanandan Mahodaya. बाह्याभ्यन्तरविषयाच्छेपी चतुर्थः। Uttamam. This sutra as well. ततः क्षीयते प्रकाशावरणम्। Okay. Mahodaya, there's a rule which we follow when there is visarga followed by ksha. So we tell the two dots completely. It has to be tataha kshiyate. Do you want to try that way? ततः क्षीयते प्रकाशावरणम्। उत्तमं महोदय, धन्यवादाः। कविता भगिनी। धन्यवादः। राम राम राम। राम राम। धारणासु च योग्यता मनसः। उत्तमम्। One more sutra. स्वविषया सम्प्रयोगी चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः। Excellent. उत्तमं भगिनी, धन्यवादाः। धन्यवादः। पद्मावती भगिनी। स्वविषया सम्प्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः। उत्तमं भगिनी, one more sutra. ततः परमावश्यतेन्द्रियाणाम्। Excellent. धन्यवाद, धन्यवादः भगिनी। धन्यवादाः। रवीश महोदय। स्वविषया सम्प्रयोगे चित्तस्वरूपानुकारः इवेन्द्रियाणां प्रत्याहारः। Excellent, महोदय. Well told. Please try this as well. ततः परमावश्यतेन्द्रियाणां। ततः परमा, perfect the way you told. That is how it sounds. ततः परमा, the visarga becomes that sound. ततः परमा वश्यतेन्द्रियाणां. Do you want to try this again? ततः परमावश्यतेन्द्रियाणां। उत्तमं महोदय. Hope that answers your question. धन्यवादाः। धन्यवादः। प्रियांका भगिनी। सन्तोषादुन्नतं सुखलाभः। Okay. So here it is सन्तोषादनुत्तमः. Uttama we know. Anuttama sukhalabhah. सन्तोषादनुत्तमः सुखलाभः. Do you want to try one more time, भगिनी? Yes. सन्तोषादुत्तम सुखलाभः। Okay. We know uttama. Anuttama should be the word. सन्तोषादनुत्तमः सुखलाभः. Can we try one more time? सन्तोषादुत्तम सुखलाभः। Okay. Please try one more sutra. कायेन्द्रियसिद्धिर्शुद्धिक्षयात्तपसः। Okay. Very good, भगिनी. धन्यवादाः. Let's keep practicing. Santosh महोदय। कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः। Excellent, महोदय। स्वाध्यायादिष्टदेवता सम्प्रयोगः। उत्तमं, धन्यवादाः महोदय। जगन्नाथन् महोदय। समाधिसिद्धिरीश्वरप्रणिधानात्। Okay, one more. स्थिरसुखमासनम्। Excellent, धन्यवादाः। राधा भगिनी। Yes, madam. हा, 47, प्रयत्न। प्रयत्नशैथिल्यानन्त समापत्तिभ्यां। प्रयत्न। प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः ततो द्वन्द्वानभिघातः। उत्तमं भगिनी, धन्यवादाः। प्रेमा प्रभाकरन् भगिनी। राम राम। राम। तस्मिन् सति श्वास प्रश्वासयोर्गतिविच्छेदः प्राणायामः। Okay. Pranayamah. Just that part, can we repeat? प्राणायामः। उत्तमम्। Do you want to try this as well? Yes, ma'am. बाह्याभ्यन्तरस्तब् sorry बाह्याभ्यन्तरस्तम्भवृत्तिदेशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः। उत्तमम्। The very fact that you're trying to tell it in one breath, excellent. Just one small place, Vrittir Desha. So the R, it was heard as Vritti Desha, but otherwise excellent. वृत्तिर्देशकाल। Thank you. धन्यवादाः। All right, we have practiced all the sutras. Julia Bhagini, do you want to try this? Yes. Okay, please go ahead. बाह्याभ्यन्तर विषया क्षेपी चतुर्थः। Yeah, let's Again. Practice more. Yes. बाह्याभ्यन्तर विषय क्षेपी चतुर्थः। उत्तमम्। One more sutra. ततः क्षीयते प्रकाशवारणम्। प्रकाशावरणम्। प्रकाशावरणम्। Excellent. उत्तमं भगिनी, धन्यवादाः। धन्यवादः। All right. Let's conclude the practice session here. It's very nice to see all of you chant just yesterday's sutras so well today. Let's keep practicing. The recordings are always available. धन्यवादाः. See you all at 6 a.m. tomorrow. Ram Ram Ram. We'll do the Shanti Mantraha. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः। राम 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 सर्वेभ्यः।